दशकं 41 पूतनामोक्षम् प्रजेश्वरशौरिवरो निशम्या समाव्रजन्नध्वनिवीरजेदा निष्पिष्टनिःशेषतरुण्डिवीक्षे कञ्चित्तदात्तं शरणं गदस्त्वां निशम्य गोपी वदनादुदन्तं सर्वे विगोभावयविस्मयान्ता तत्पादितं घोरपिशाचदेहं देहुर्विदूरे रघुदारकृतं तत्पीडभूतस्तनतच्चरीरात् समुच्चलन्मुच्चदरो विदूमः शङ्खमदादादरवक्किमेष किं चान्दनो गल्गुलरोदवेदि मदङ्गसङ्गस्य बलं न दूजे क्षणेन तावत् भवदामभिस्यात् यत्तुल्लभं वल्लभतल्लदेभ्यः सम्पूतनामादनुदातु गन्धिं चित्रं विशाच्यानहतः कुमारः चित्रं पुरेवागरिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरतेन माक्षे दिने दिने तत्प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशरो व्रजोऽयं भवन्निवासादयि प्रमोदसान्द्रपरिणो विरेजे गृहेषु ते कोमलरूपः समिदः कदा सङ्गुलिराकमन्यः प्रत्येषु कृत्येषु भवन्निरीक्षा समागता प्रत्यगमत्यनन्दन् अहो कुमारो महिदत्तदृष्टिः स्मितं कृतं मां प्रतिवल्सकेन एष्येहि मामित्युपचार्यपाणि त्वयीश किं न कृतं वधूभिः भवद्बभुस्पर्शनकौतुकेन करात्करं घो भवदूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बे लोलं वरुलामलासीः नीपाययन्ति कनमङ्गगं त्वां विलोकयन्ति वदनं गसन्ति दशां यशोदा कथमां न भेदे सादादृशः पावितरे गदात्माम् ॐ श्रीपूतनसंहारिणे नमः ॐ श्रीयशोधबालने नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।